स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः संस्कृतं स्वागतं। सा मे वाग्देवतेयं न्योसत्वदने सर्वदा सुप्रसन्ना। अद्य वयम् अनारिकायाः जिज्ञासा इति पाठस्य अभ्यासं सम्पादयामः। एका बालिका आसीत् तस्याः नाम अनारिका इति। तस्याः मनसि सर्वदा बहु जिज्ञासा भवति स्म। अतः सा बहु प्रश्नान् पृच्छति स्म। एकस्मिन् दिने सा प्रातः उत्थाय अनुभवति यत् सा अद्य सुखी नास्ति। एतत् अवगत्य सा भ्रमणार्थं बहिः गच्छति। यदा सा बहिः गच्छति तदानीं पश्यति तत्र नगरे सर्वेपि मार्गाः सुसज्जिताः आसन्, अतीव रमणीयतया अलङ्कृताः। सा चिन्तयति किमर्थम् अद्य मार्गाः अलङ्कृताः, किं कारणम् इति। तदानीं सा स्मरति यत् तस्मिन् दिने मन्त्री तत् नगरम् आगच्छति इति। सा गृहम् आगत्य स्वस्य पितरं पृच्छति, पितः अद्य कः विशेषः, अद्य मन्त्री किमर्थम् आगच्छति इति। तदानीं पिता, मन्त्री नद्याः उपरि नूतनसेतुः निर्मितः अस्ति, तस्य उद्घाटनार्थं मन्त्री आगच्छति इति वदति। पुनः अनारिका पृच्छति, किं सेतोः निर्माणं मन्त्री करोति? तदानीं पिता वदति, नास्ति, सेतुनिर्माणं तु कर्मकराः कुर्वन्ति। तदानीं पुनः पृच्छति, किं कर्मकराः सेतुनिर्माणं कुर्वन्ति, तदर्थं मन्त्री किमर्थम् आगच्छति इति। तदानीं पिता वदति, सः देशस्य मन्त्री अस्ति, अतः सः आगच्छति। पुनः अनारिका पृच्छति, सेतोः निर्माणार्थं याः शिलाः अपेक्षन्ते, किं ताः शिलाः मन्त्री ददाति? पिता वदति, मन्त्री कथं शिलाः ददाति? जनाः प्रस्तराणि शिलाः पर्वतेभ्यः आनयन्ति। पुनः अनारिका पृच्छति, किं शिला आनयनार्थं धनं मन्त्री ददाति? यदि मन्त्री ददाति तर्हि तस्य समीपे धनं कुतः आगच्छति इति पृच्छति। तदानीं पिता वदति, अरे, जनाः सर्वकाराय धनं प्रयच्छन्ति कररूपेण, तेन धनेन सर्वकारः सेतोः निर्माणं करोति। पुनः अनारिका पृच्छति, यदि जनाः धनं यच्छन्ति, कर्मकराः कार्यं कुर्वन्ति, तर्हि मन्त्री किमर्थम् आगच्छति? तदानीं पिता वदति, सः अस्माकं देशस्य मन्त्री अस्ति, सः जनानां प्रतिनिधिः अस्ति। जनानां प्रतिनिधिरूपेण सः सेतोः निर्माणार्थम् आगच्छति। भवती बहून् प्रश्नान् पृच्छति, अतः शीघ्रं सुसज्जा भूत्वा विद्यालयं गच्छतु इति पिता वदति। तथापि अनारिकायाः मनसि बहवः प्रश्नाः भवन्ति एव। एवं बालानां विकासः, बुद्धिविकासः प्रश्नैः एव भवति इति अयं पाठः सम्यक् वदति। So my dear boys, from this lesson you have to learn that never kill your curiosity, never hesitate to ask questions, keep on asking questions until you get it clear. भवतु, यदि भवतां कापि समस्या अस्ति, you are free to ask me at any time. Please send me a message in the WhatsApp. I will definitely attend your doubts. धन्यवादाः. इदानीम् अभ्यासस्य आरम्भं कुर्मः. Now we will start the exercises. उच्चारणं कुरुतां. मन्त्री, कर्मकराः, भ्रातॄणां, नेतरि,
निर्माणं जिज्ञासा उद्घाटनार्थम् अपृच्छत् भ्राता भ्रात्रा पिते पित्रे पितृभ्यां चिन्तयन्ति चिन्तयति। पुनरेकवारं पठामः। मन्त्री कर्मकराः भ्रातॄणां नेतरि निर्माणं जिज्ञासा उद्घाटनार्थम् अपृच्छत् भ्रात्रा पित्रे पितृभ्यां चिन्तयति। द्वितीयः अभ्यासः। Do you want to know the meanings of first word? Mantri, minister. Karmakaraha, labors. Bhratrunam, brothers. Netari, in the leader. Nirmanam, construction. Jignasa, curiosity to know. Eager to know. Udghatanartham, to inaugurate. Aprichat, asked. Bhratra, by brother. Pitre, to father. Pitrubhyam, by fathers. Chintayanti, think. Adholikitaanam prashnaanam uttarani likhata. Answer these questions. Kasyaha mahati jignasa vartate. Uttaram अनारिकायाः। द्वितीयः प्रश्नः। मन्त्री किमर्थम् आगच्छति? मन्त्री किमर्थम् आगच्छति? उत्तरं सेतोः उद्घाटनार्थम्। अत्र तु एकपदेन इति नास्ति, तस्मात् भवन्तः पूर्णवाक्येन उत्तराणि लिखन्तु। पुनः प्रथमप्रश्नात् वदामि। कस्याः महती जिज्ञासा वर्तते? अनारिकायाः महती जिज्ञासा वर्तते। द्वितीयः प्रश्नः। मन्त्री किमर्थम् आगच्छति? उत्तरं मन्त्री सेतोः उद्घाटनार्थम् आगच्छति। तृतीयः प्रश्नः। सेतोः निर्माणं के अकुर्वन्? सेतोः निर्माणं के अकुर्वन्? उत्तरं सेतोः निर्माणं कर्मकराः अकुर्वन्। सेतोः निर्माणं कर्मकराः अकुर्वन्। चतुर्थः प्रश्नः। सेतोः निर्माणाय कर्मकराः प्रस्तराणि कुतः आनयन्ति? सेतोः निर्माणाय कर्मकराः प्रस्तराणि कुतः आनयन्ति? उत्तरं सेतोः निर्माणाय कर्मकराः प्रस्तराणि पर्वतेभ्यः आनयन्ति। पर्वतेभ्यः आनयन्ति। अन्तिमः प्रश्नः। के सर्वकाराय धनं प्रयच्छन्ति? के सर्वकाराय धनं प्रयच्छन्ति? उत्तरं प्रजाः सर्वकाराय धनं प्रयच्छन्ति। प्रजाः सर्वकाराय धनं प्रयच्छन्ति। के सर्वकाराय धनं प्रयच्छन्ति? प्रजाः सर्वकाराय धनं प्रयच्छन्ति। पुनरेकवारं सर्वेषां प्रश्नानाम् उत्तराणि वदामि। कस्याः महती जिज्ञासा वर्तते? अनारिकायाः महती जिज्ञासा वर्तते। मन्त्री किमर्थम् आगच्छति? मन्त्री सेतोः उद्घाटनार्थम् आगच्छति। सेतोः निर्माणं के अकुर्वन्? सेतोः निर्माणं कर्मकराः अकुर्वन्। सेतोः निर्माणाय कर्मकराः प्रस्तराणि कुतः आनयन्ति?
सेतोः निर्माणाय कर्मकराः प्रस्तराणि पर्वतेभ्यः आनयन्ति। के सर्वकाराय धनं प्रयच्छन्ति? प्रजाः सर्वकाराय धनं प्रयच्छन्ति। अनन्तराभ्यासः। रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कुरुताम्। फ्रेम् द क्वश्चन्स्। इदानीं पश्यामः। क अनारिकायाः प्रश्नैः सर्वेषां बुद्धिः चक्रवत् भ्रमति। अनारिकायाः आकारान्त स्त्रीलिङ्ग षष्ठी एकवचनं। तस्मात् प्रश्ननिर्माणम् एवं भवति। कस्याः प्रश्नैः सर्वेषां बुद्धिः चक्रवत् भ्रमति। अनारिकायाः कस्याः। द्वितीयं वाक्यं। मन्त्री सेतोः उद्घाटनार्थम् आगच्छति। उद्घाटनार्थं कारणं। यत्र कारणं भवति तत्र किमर्थं। मन्त्री सेतोः किमर्थम् आगच्छति? उद्घाटनार्थं किमर्थं? कर्मकराः सेतोः निर्माणं कुर्वन्ति। तृतीयं वाक्यं। कर्मकराः सेतोः निर्माणं कुर्वन्ति। कर्मकराः प्रथमा विभक्ति बहुवचनं। कर्मकरः कर्मकरौ कर्मकराः। तस्मात् प्रश्नं कः कौ के। कर्मकराः के सेतोः निर्माणं कुर्वन्ति। पर्वतेभ्यः प्रस्तराणि आनीय सेतोः निर्माणं भवति। पर्वतेभ्यः प्रस्तराणि आनीय सेतोः निर्माणं भवति। पर्वतेभ्यः पंचमी विभक्ति बहुवचनं। कस्मात् काभ्यां केभ्यः इति। तस्मात् पर्वतेभ्यः केभ्यः प्रस्तराणि आनीय सेतोः निर्माणं भवति। अन्तिमं वाक्यं। जनाः सर्वकाराय देशस्य विकासार्थं धनं ददति। सर्वकाराय चतुर्थी विभक्ति एकवचनं। सर्वकाराय इति स्थाने कस्मै इति लेखनीयम्। जनाः कस्मै देशस्य विकासार्थं धनं ददति इति भवति। पुनरेकवारं पश्यामः। अनारिकायाः कस्याः उद्घाटनार्थं किमर्थं कर्मकराः के पर्वतेभ्यः केभ्यः सर्वकाराय कस्मै। एवं अद्य अस्माभिः स्पष्टम् उच्चारणं कुरुत सर्वेषामपि पदानाम् अर्थः अपि ज्ञातः। अनन्तरम् आसीत् प्रश्नानाम् उत्तराणि लिखतः। एवम् अस्माभिः प्रश्नानाम् उत्तराणि अपि सम्पादितानि। अनन्तरं रेखाङ्कितानि पदानि आधृत्य प्रश्ननिर्माणं कुरुत इत्यत्र अस्माभिः प्रत्येकस्यापि वाक्यस्य प्रश्ननिर्माणं सम्पादितम् अस्ति। श्वः चतुर्थम् अभ्यासम् एवं तदग्रिमम् अभ्यासं च पठिष्यामः। भवतु शुभदिनं, भवतु अनुदिनं, स्वस्थाः जीवन्तु, गृहे एव वसन्तु। धन्यवादाः।